प्रियाः छात्राः, वयं श्रीमदप्पय्य दीक्षित विरचितस्य शास्त्रसिद्धान्तलेशसंग्रहस्य विषये अत्र आलोचनं कुर्मः। आदौ मङ्गलश्लोकाः। ॐ श्रुतिस्मृतिपुराणानामालयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करम्। वेदान्तार्थविभासकाय गुरवे शान्ताय सन्न्यासिने नानावादिनगेन्द्रसङ्घपवये योगीन्द्रवन्द्याय च मोहध्वान्तदिवाकराय भगवत्पादाभिधां बिभ्रते तस्मै भाष्यकृते नमोऽस्तु सततं पूर्णाय बोधात्मने। ईश्वरो गुरुरात्मेति मूर्तिभेदविभेदिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। जननीं शारदां देवीं रामकृष्णं जगद्गुरुं पादपद्मे तयोः श्रित्वा प्रणमामि मुहुर्मुहुः। नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे। शास्त्रसिद्धान्तलेशसंग्रहस्य प्रथमपरिच्छेदे इदं प्रथमं भाषणम्। अत्र अस्माकम् आलोच्य विषयः अस्ति ग्रन्थपरिचयः आरम्भश्लोकाश्च। आदौ शास्त्रसिद्धान्तलेशसंग्रहस्य कर्ता श्रीमान् अप्पय्य दीक्षितः। अयम् आचार्यः षोडशशतकीयः आसीत्। तमिळ् भाषायाम् अयम् आचार्यः सश्रद्धं दीक्षितर् इति निर्दिश्यते। अस्य आचार्यस्य स्वनाम तमिळ् भाषायाम् अस्ति अप्पय्यः इति। अत्र पकारद्वयं यकारद्वयं च वर्तते। अद्यतनीय तमिळ्नाडुराज्यस्य तिरुवण्णामलै जनपदे अस्य आचार्यस्य जन्म। आचार्यस्य पिता रङ्गराजाध्वरी। विनायकसुब्रह्मण्यन् इति आचार्यस्य अपरं नाम। सुप्रसिद्धस्य आलङ्कारिकस्य जगन्नाथपण्डितस्य अप्पय्य दीक्षितः समकालीनः आसीत्। अप्पय्य दीक्षितः शाङ्करे अद्वैते, विशिष्टाद्वैते, द्वैते, श्रीकण्ठशैवे, व्याकरणे, पूर्वमीमांसायाम्, अलङ्कारशास्त्रे, भक्तिशास्त्रे, अन्येषु च शास्त्रेषु बहुविधान् ग्रन्थान् विरचितवान्। भामतीम् आश्रित्य वयं जानीमः सूत्रभाष्यस्य व्याख्यानप्रस्थानमेकं भामतीप्रस्थानम् इति नाम्ना प्रसिद्धम्। अत्र प्रस्थाने भामतीप्रस्थाने कल्पतरुपरिमलं विरच्य पञ्चग्रन्थीम् अयम् आचार्यः अपूरयत्। पञ्चग्रन्थी इति शब्देन भामतीप्रस्थाने पञ्चग्रन्थाः निर्दिश्यन्ते। इमे ग्रन्थाः भवन्ति क्रमशः ब्रह्मसूत्रं, ब्रह्मसूत्रमधिकृत्य शङ्करभगवत्पादानां शारीरकमीमांसाभाष्यं, भाष्यमधिकृत्य भामती, भामतीटीकायाः अमलानन्दस्वामी विरचितं कल्पतरुनामकं व्याख्यानं,
कल्पतरोः परिमलाख्यम् अप्पय्यदीक्षितविरचितं व्याख्यानं च। शाङ्कराद्वैतशास्त्रपरम्परायाः गौडान्तकालस्य अन्तिमभागे अप्पय्यदीक्षितः अभवत्। गौडान्तकालः इति शाङ्कराद्वैतशास्त्रपरम्परायाः उदात्तः कालखण्डः उच्यते। गौडान्तकालशब्दस्य आद्यः गौडः गौडभगवत्पादाचार्यः, अन्तिमः गौडः गौडब्रह्मानन्दसरस्वती। गौडपादाचार्यान् आरभ्य गौडब्रह्मानन्दसरस्वती पर्यन्तं यः कालः सः शाङ्कराद्वैतशास्त्रपरम्परायाः गौडान्तकालः इत्युच्यते। अस्य कालस्य अन्तिम अवसरे अप्पय्यदीक्षितः षोडशशतके समभवत्। श्रीमदप्पय्यदीक्षितस्य केचन प्रसिद्धाः ग्रन्थाः। प्रथमं शाङ्करे वेदान्तशास्त्रे आचार्यस्य बहवः ग्रन्थाः स्थिताः। तेषु अतीव प्रसिद्धाः त्रयः सन्ति। वेदान्तकल्पतरुपरिमलः, सिद्धान्तलेशसङ्ग्रहः, न्यायरक्षामणिश्च। प्रथमः वेदान्तकल्पतरुपरिमलः अस्ति। परिमलाख्या टीका भामतीप्रस्थानस्य पञ्चग्रन्थ्याम् अयं ग्रन्थः पञ्चमः। सिद्धान्तलेशसङ्ग्रहः इति प्रसिद्धः ग्रन्थः अस्माकमत्र विचारविषयभूतः। न्यायरक्षामणिः अपरः प्रसिद्धः शाङ्करवेदान्ते अस्याचार्यस्य ग्रन्थः। इतरवेदान्तपरम्परासु अप्पय्यदीक्षितस्य शिवार्कमणिदीपिका अतीव प्रसिद्धः ग्रन्थः। शिवाद्वैते श्रीकण्ठभाष्यं स्थितं। श्रीकण्ठभाष्यं शिवाद्वैतपरम्परायां विरचितं ब्रह्मसूत्रभाष्यमस्ति। अस्य कर्ता श्रीकण्ठाचार्यः, श्रीकण्ठशिवाचार्यो वा। अस्य श्रीकण्ठभाष्यस्य समर्थनात्मकं व्याख्यानमस्ति अप्पय्यदीक्षितविरचिता शिवार्कमणिदीपिका। रामानुजशृङ्गभङ्गः इति श्रीमदप्पय्यदीक्षितस्य अपरः ग्रन्थः अस्ति। विशिष्टाद्वैतमतस्य खण्डनात्मकः अयं ग्रन्थः। माध्वमतस्य खण्डनात्मकौ द्वौ ग्रन्थौ अप्पय्यदीक्षितस्य प्रसिद्धौ मध्वतन्त्रमुखमर्दनं तत्त्वमुद्राविद्रावणं च। पूर्वमीमांसायां विधिरसायनम् उपक्रमपराक्रमः इति द्वौ ग्रन्थौ प्रसिद्धौ। पाणिनीयव्याकरणे पाणिनीयतन्त्रवादनक्षत्रमाला इति ग्रन्थः प्रसिद्ध्यति। अलङ्कारशास्त्रे च कुवलयानन्दः, चित्रमीमांसा चेति द्वौ ग्रन्थौ अस्याचार्यस्य भृशं प्रसिद्धौ। कुवलयानन्दः अस्माकमत्र पाठ्येपि वर्तते। शास्त्रसिद्धान्तलेशसङ्ग्रहस्य चत्वारः परिच्छेदाः विद्यन्ते। यथा न्यायप्रस्थानस्य ब्रह्मसूत्रग्रन्थस्य चत्वारः अध्यायाः सन्ति। समन्वयः, अविरोधः, साधनं, फलं चेति नामभिः प्रसिद्धाः चत्वारः अध्यायाः। तद्वदेव अस्य सिद्धान्तलेशसङ्ग्रहग्रन्थस्यापि चत्वारः परिच्छेदाः। तत्र सूत्रग्रन्थस्य ब्रह्मसूत्रग्रन्थस्य आद्ये अध्याये समन्वयोक्तिमुखेन अद्वैतशास्त्रस्य प्रमेयभूतं ब्रह्म बहुधा पर्यालोचितम्। तदनन्तरं ब्रह्मसमन्वये वेदान्तानाम् अन्यप्रमाणैः अविरोधप्रदर्शनात्मकः अविरोधाध्यायः प्रवृत्तः। तत्र अविरोधाख्ये अध्याये
अद्वैतशास्त्रानुकूलानां प्रमाणानाम् अद्वैतशास्त्रप्रतिकूलानां प्रमाण आभासानां च चिन्ता विहिता। तदनन्तरं साधनविषये विचारितं साधनाख्ये तृतीये अध्याये। ततश्च ब्रह्मविद्यायाः फलस्वरूपं चतुर्थे फलाध्याये निरूपितम्। एवमेव अत्र शास्त्रसिद्धान्तलेशसङ्ग्रहे अपि प्रथमपरिच्छेदे श्रवणाख्यविचारकर्तव्यताम् उपक्रम्य, अत्र उपक्रमः आरम्भः श्रवणविधिविचारे वर्तते। श्रवणविधिविचारपुरस्सरं परिच्छेदस्य विषयाः आरब्धाः। तत्र ब्रह्माख्यं वेदान्तप्रमेयमेव समन्वयमुखेन आचार्यैः विशेषतो विचारितम्। एवं वेदान्तसमन्वयसम्बद्धाः ब्रह्मप्रमेयसम्बद्धाः विषयाः प्रकृतग्रन्थस्य प्रथमे परिच्छेदे आचार्येण विचारिताः। द्वितीयपरिच्छेदे यथा ब्रह्मसूत्रग्रन्थस्य द्वितीयाध्याये अविरोधः विचारितः, अत्रापि अविरोधसम्बद्धाः विषयाः विचारिताः। अत्र तृतीये परिच्छेदे यथा ब्रह्मसूत्रे तथैव साधनसम्बद्धाः विषयाः, चतुर्थे च यथा ब्रह्मसूत्रे तथैव अत्रापि फलसम्बद्धाः विषयाः। एवं ब्रह्मसूत्रग्रन्थस्य अध्यायविभागः विषयविभागश्च यथा कृतः वर्तते तथैव अत्र शास्त्रसिद्धान्तलेशसङ्ग्रहेऽपि अप्पय्यदीक्षिताचार्येण विषयाः विभक्ताः। सिद्धान्तलेशसङ्ग्रहस्य द्वे व्याख्ये प्रसिद्धे। गंगाधरेन्द्रसरस्वत्याः वेदान्तसिद्धान्तसूक्तिमञ्जरी इति एकं व्याख्यानम्, अच्युतकृष्णानन्दतीर्थस्य कृष्णालङ्कारटीका इति अपरं व्याख्यानम्। अनयोः व्याख्यानयोः मध्ये वेदान्तसिद्धान्तसूक्तिमञ्जरी पद्यात्मिका वर्तते, कारिकामयी। कृष्णालङ्कारटीका तु गद्यात्मिका। अथ सिद्धान्तलेशसङ्ग्रहस्य आरम्भश्लोकान् वाचयामि। अधिगतभिदा पूर्वाचार्यानुपेत्य सहस्रधा सरिदिव महीभेदान् सम्प्राप्य शौरिपदोद्गता जयति भगवत्पादश्रीमन्मुखाम्बुजनिर्गता जननहरणी सूक्तिर्ब्रह्माद्वयैकपरायणा प्राचीनैर्व्यवहारसिद्धविषयेष्वात्मैक्यसिद्धौ परम् सन्नह्यद्भिरनादरात् सरणयो नानाविधादर्शिताः तन्मूलानिह सङ्ग्रहेण कतिचित् सिद्धान्तभेदान् धियः शुद्ध्यै सङ्कलयामि तातचरणव्याख्यावचख्यापितान् तेषूपपादनापेक्षान् पक्षान् प्रायो यथामति युक्त्योपपादयन्नेव लिखाम्यनतिविस्तरम् इति त्रयः श्लोकाः सिद्धान्तलेशसङ्ग्रहस्य आदौ आचार्येण उपनिबद्धाः सन्ति। अथ येषां श्लोकानाम् अन्वयं वच्मि। प्रथमश्लोकस्य अन्वयः। महीभेदान् सम्प्राप्य शौरिपदोद्गता सरिदिव पूर्वाचार्यान् उपेत्य सहस्रधा
अधिगतभिदा भगवत्पाद श्रीमन्मुखाम्बुज निर्गता जननहरणी ब्रह्माद्वयैकपरायणा सूक्तिः जयति। अत्र श्री शंकर भगवत पूज्यपादानां भाष्यसूक्तिः भाष्योक्तिः शौरिपदोद्गता सरिदिव इति उपमा कृता। शौरिपदोद्गता सरित् भगवती गंगा। यथा गंगा महीभेदान् पर्वतप्रदेशान् संप्राप्य बहुधा भिन्ना भवति, बहुधाराभिः सा प्रवहति। तद्वत् भगवत्पादानां श्रीमन्मुखाम्बुजात् निर्गता भाष्यसूक्तिः का सा सूक्तिः जननहरणी जन्म विनाशिनी मोक्षप्रदा इत्यर्थः। अपि च ब्रह्माद्वयैकपरायणा ब्रह्म यदद्वयं तत्त्वं वेदान्तानां प्रमेयं तदैकपरायणा तद्विषयिणी। इयं भगवत्पादसूक्तिः जयति इति भाष्यस्य प्रशंसा अत्र विहिता। अपि च सा भाष्यसूक्तिः बहुप्रस्थानभिन्ना इत्यपि सूचितम्, यथा गंगा। अथ द्वितीयश्लोकस्य अन्वयः। व्यवहारसिद्धविषयेषु अनादरात् आत्मैक्यसिद्धौ परं सन्नह्यद्भिः प्राचीनैः सरणयः नानाविधाः दर्शिताः तन्मूलान् कतिचित् सिद्धान्तभेदान् तातचरणव्याख्यावचः ख्यापितान् धियः शुद्ध्यै इह संग्रहेण संकलयामि। श्लोकेऽस्मिन् भाष्यमाश्रित्य प्रस्थानभेदः वेदान्तशास्त्रे कथमागतः, अद्वैतशास्त्रे भाष्यव्याख्यानप्रस्थानानि नानाविधानि कथं जातानि इत्यत्र समाधानं प्रदत्तम्। आचार्याः शंकरभगवत्पादेभ्यः परमागताः अद्वैताचार्याः व्यवहारसिद्धविषयेषु अनादरवन्तः आसन्। तेषाम् आविद्यकविषयेषु जीवेश्वरजगद्विषयेषु अनादरः एव आसीत्। तर्हि कुत्र आदरः तेषाम्? अद्वैते आत्मैक्ये आदरः। आत्मैक्यस्य संसाधने एव तेषां तात्पर्यमासीत्। आत्मैक्यसिद्धौ परं तेषां सन्नाहः आसीत्। तादृशैः प्राचीनैः आचार्यैः भाष्यव्याख्यानाय प्रवृत्तैः वेदान्तप्रक्रियाः नानाविधाः दर्शिताः। तेषां भाष्यव्याख्यानप्रक्रियाणां मूलभूताः भिन्नभिन्नाः ये सिद्धान्ताः सन्ति तान् धियशुद्ध्यै चित्तशुद्ध्यै अत्र अहं संग्रहेण संकलयामि इति प्रतिजानीते आचार्यः। अत्र इमे सिद्धान्ताः भाष्यव्याख्यानप्रस्थानानां नानाविधानां मूलभूताः मया कथं ज्ञाताः इत्यपि आचार्यः वदति। मया इमे सिद्धान्तभेदाः तातचरणव्याख्यावचः ख्यापिताः ज्ञाताः। तातचरणस्य रङ्गराजाध्वरी अस्य आचार्यस्य तातः पित्रा एव इमे सिद्धान्तभेदाः मह्यं ख्यापिताः। पितुः व्याख्यावचांसि यानि
तैः व्याख्यावचोभिः इमे सिद्धान्ताः मह्यं ख्यापिताः ज्ञापिताः तथा च मया ज्ञाताः इति आचार्यः अत्र सूचयति। अथ तृतीयश्लोकस्य अन्वयः। तेषु उपपादनापेक्षान् पक्षान् युक्त्या प्रायः यथामति उपपादयन् एव अनतिविस्तरं लिखामि। पूर्वश्लोके उक्तं पित्रा व्याख्याय मह्यं ज्ञापिताः ये सिद्धान्तभेदाः भाष्यव्याख्यान सरणीनां मूलभूताः तान् अत्र संकलयामि संग्रहेण इति प्रतिज्ञातम्। एवं संग्रहकरणे प्रवृत्ते संग्रहकरणाय प्रवृत्तेन मया यत्र पक्षाः उपपादनापेक्षाः भविष्यन्ति, यत्र कश्चन सिद्धान्तः युक्त्या उपपादनीयः भविष्यति, तादृशं सिद्धान्तमहं यथामति उपपादयन्नेव लिखामि, युक्त्या समर्थयन् एव लिखामि, किन्तु अनतिविस्तरमेव लिखामि, संग्रहेणैव लिखामि, तत्र विस्तरमधिकं न करोमि इति आचार्यः अस्मिन् श्लोके अस्मान् ज्ञापयति। अथ येषाम् आरम्भश्लोकानां तात्पर्यम्। प्रथमश्लोके तात्पर्यं बहु अस्ति, विशेषतः आरम्भे अध्येतॄणाम् उपकारकं यत् तदत्र संगृहीतम्। प्रथमश्लोके आचार्यः इदं सूचयति किं भगवत्पादीय भाष्यस्तुतिमुखेन भाष्य तद्व्याख्यानात्मक शास्त्र प्रतिपाद्य ब्रह्मतत्त्वानुसन्धानरूपं मङ्गलाचरणं प्रथमश्लोके कृतं। ग्रन्थस्य निर्विघ्नपरिसमाप्तिः ग्रन्थस्य प्रचयगमनसिद्धिश्च अत्र आचार्येण इष्टा। भगवत्पादानां भाष्यसूक्तिः जयति इत्युक्तं प्रथमश्लोके। तस्याः सूक्तेः विशेषणानि च उक्तानि, उपमानं च किञ्चिदुक्तं भगवती गङ्गा। एतद्द्वारा मङ्गलाचरणं कृतं, ग्रन्थस्य निर्विघ्नपरिसमाप्तिरिष्टा, ग्रन्थस्य प्रचयगमनमिष्टम्। अथ द्वितीयं तात्पर्यं भाष्यस्य व्याख्यानप्रस्थानानि भिन्नानि सन्ति। तत्र उक्तं यथा भगवती गङ्गा एकापि पर्वतप्रदेशान् प्राप्य, हिमालयप्रान्तप्रदेशान् प्राप्य बहुधाराभिः विभक्ता भवति, तद्वत् भाष्यसूक्तिरपि भगवत्पाद श्रीमन्मुखाम्बुज निर्गता वेदान्त भाष्यसूक्तिः बहुप्रस्थानैः विभक्ता इत्युक्तम्। एवञ्च भगवत्पादीय भाष्यस्य व्याख्यानप्रस्थानानि भिन्नानि सन्ति इति बोधितम्। तृतीयं भगवत्पादपरकालीनैः आचार्यैः प्राचीनैः भाष्यार्थव्याख्यानपूर्वकं प्रस्थानानि नानाविरचितानि। अथ चतुर्थं गंगा यथा बहुविधधाराभिः समतलभुवि नानादेशेभ्यो, अत्र चतुर्थी अस्ति पंचमी नास्ति, नानादेशेभ्यः यथापेक्षितं जलं नयति। क्वचित् देशे अधिकं जलं प्राप्यते चेत् संप्लवः उपप्लवः अथवा वन्या सा भवेत्। क्वचित् अधिकजलस्य अपेक्षा, क्वचित् देशे अल्पजलापेक्षा। गंगा च बहुधारा भिन्ना, देशभेदेन जलमपि यथापेक्षितं नयति। तद्वत् इमानि
व्याख्यानप्रस्थानानि भाष्यमाश्रित्य प्रवृत्तानि बहुविधानां जिज्ञासूनां कृते यथाधिकारं नानाप्रक्रियाभिः भाष्यार्थं बोधयति। यथा गंगा तथैव भाष्यमाश्रित्य प्रवृत्तानि प्रस्थानानि। यथा गंगायाः जलं बहुधाराभिः प्रवहत् नानादेशेभ्यो यथापेक्षितं कार्यं करोति, तद्वत् व्याख्यानप्रस्थानानि भाष्यमाश्रित्य प्रवृत्तानि यथाधिकारम् अधिकारम् आश्रित्य अधिकारम् अनतिक्रम्य जिज्ञासूनां कृते वेदान्तशास्त्रतात्पर्यं बोधयति। सर्वेपि समानप्रक्रियया शास्त्रार्थं ग्रहीतुं न पारयन्ति। पंचमं सूक्तिपदबोधितस्य भाष्य तद्व्याख्यानात्मक वेदान्तशास्त्रस्य अनुबन्धाः लक्ष्यन्ते। अस्मिन् प्रथमे श्लोके अनुबन्धाः अधिकारी विषयः सम्बन्धः प्रयोजनम् इतीमे अनुबन्धाः अपि शास्त्रस्य लक्षिताः सन्ति। शास्त्रञ्च सूक्तिपदेन बोधितम्। भगवत्पाद श्रीमन्मुखाम्बुज निर्गता सूक्तिः इति भगवत्पादीय भाष्यं गृहीतम्। भाष्यञ्च भाष्यव्याख्यानात्मक शास्त्रञ्च सूक्तिपदेन ज्ञायते। तस्य शास्त्रस्य अनुबन्धाः अत्र लक्षिताः। कथम्? ब्रह्माद्वयैकपरायणा इति सूक्तेः विशेषणं प्रदत्तम्। अनेन विशेषणेन अद्वैतब्रह्मरूपः विषयः बोधितः। सूक्तिः जननहरणी इत्युक्तम्। अनेन विशेषणेन मुक्तिरूपमेव अस्य शास्त्रस्य प्रयोजनम् इत्युक्तम्। जननहरणं मुक्तौ भवति। अतएव अर्थात् मुक्तिकामः एव अत्र अधिकारी इत्यपि बोधितम्। सम्बन्धास्तु यथायथं ज्ञायन्ते एव। अथ द्वितीय श्लोके किं तात्पर्यम् इति पश्यामः। प्रथमं द्वितीय श्लोके आचार्यः चिकीर्षितम् अत्र श्लोके प्रतिजानीते। मया किं कर्तुमिष्टं शास्त्रसिद्धान्तलेशसंग्रहे ग्रन्थे इति अत्र प्रतिजानीते। किमिति? नानाभाष्यव्याख्यानप्रस्थानानां मूलभूतान् कतिचित् सिद्धान्तभेदान्, कतिचित् इति द्वितीयायां विभक्तौ, तातचरणव्याख्यावचः ख्यापितान् संकलयामि इत्युक्तम्। संकलनञ्च संग्रहेण करोमि इत्युक्तम्। धियशुद्ध्यै इत्यप्युक्तम्। धियशुद्ध्यैः इत्युक्तेः किं तात्पर्यम्? यदि स्वविषये आचार्यः वदति तर्हि विनयख्यापनाय। तस्य आचार्यस्य धीशुद्धिः विद्यमाना एव वर्तते। महान् आचार्यः, शास्त्रे कृतभूरिपरिश्रमः, संप्रदाये सत्संप्रदाये जातः। ईदृशः आचार्यः चित्तशुद्धिं प्राप्तवान् एव वर्तते इति वयं जानीमः। तथापि धियशुद्ध्यै संकलयामि इति किमर्थम् उक्तम्? स्वविषये उक्तवान् चेत् मम धियशुद्ध्यै इति चेत् नोक्तं मम इति वा तव इति वा। यदि मम इत्यन्वयः स्यात् तर्हि विनयख्यापनार्थम्। इतोपि धीशुद्धिः मम यथा स्यात् तथा अहं लिखामि इति। यदि अध्येतृविषये स्यात् तर्हि यथार्थम्। अस्माकं तु धीशुद्धिः वेदान्तसिद्धान्तस्य बोधनेन विचारेण च भवति। तस्मात् अस्माकम् अध्येतॄणां विषये धियशुद्ध्यै संकलयामि युष्माकम् अध्येतॄणां कृते इति चेत् यथार्थं तत्। अथ द्वितीयं भाष्यव्याख्याने प्रस्थानभेदः कथम् आगतः इति जिज्ञासायां भाष्यव्याख्याने प्रस्थानभेदः आगतः इति पूर्वस्मिन् श्लोके बोधितम्। यथा भगवती गंगा तथा भाष्यसूक्तिः नानाप्रस्थानैः प्रवहति
इति इत्युक्त्या प्रथमश्लोके आचार्यः भाष्यव्याख्याने प्रस्थानभेदः जातः अस्ति इति बोधितवान्। एवं प्रस्थानभेदः कथम् आगतः, तत्र कः हेतुः इति जिज्ञासायाम् अत्र समाधानम् उपन्यस्यते द्वितीये श्लोके। व्याख्यातॄणाम् आचार्याणाम् अविद्याकल्पितविषयेषु जीवेश्वरजगद्रूपेषु अनादरः आत्माद्वैते च आदरः आसीत् इति उक्तं खलु। प्राचीनैर्व्यवहारसिद्धविषयेषु अनादरात् आत्मैक्यसिद्धौ परं सन्नह्यद्भिः आचार्यैः। तर्हि आचार्याः कीदृशाः? आत्मैक्यसिद्धौ तात्पर्यवन्तः, सन्नह्यन्तः, किन्तु अविद्याकल्पित जागतिक विषयेषु अनादरवन्तः। तस्मात् अनया एव प्रक्रियया वेदान्तबोधनं कर्तव्यम् इति तेषां निर्बन्धः नासीत्। भाष्यस्य तात्पर्यभूतम् आत्माद्वैतं बोधनीयम् इत्येव तेषाम् इच्छा आसीत्। तस्मात् व्यावहारिकविषयेषु अनादरात् आत्मैक्यसिद्धौ आदरवत्वाच्च ते भिन्नभिन्नरूपेण वेदान्त सिद्धान्तबोधनं कृतवन्तः इत्युक्तम्। अत एव प्रस्थानभेदः भाष्यव्याख्याने समागतः इति इतः ज्ञायते। अत्र सुरेश्वरभगवत्पादानां वार्तिकश्लोकोऽपि कश्चित् समानार्थकत्वेन उद्ध्रियते। स श्लोकः अयम्: यया यया भवेत् पुंसां व्युत्पत्तिः प्रत्यगात्मनि सासैव प्रक्रियेह स्यात् साध्वी सा चानवस्थिता इति। या प्रक्रिया प्रत्यगात्मनि व्युत्पत्तिं जनयति सा प्रक्रिया तत्स्थाने साध्वी, सा प्रक्रिया च अनवस्थिता नानारूपा भवितुम् अर्हति इति अस्य श्लोकस्य तात्पर्यं गृहीत्वा बहवोऽपि आचार्याः अत्र प्रसंगे इमं श्लोकम् उद्धृत्य व्याख्यान्ति। अथ तृतीयश्लोके किं तात्पर्यं मनसि निधेयम् इति वदामि। प्रतिज्ञातस्य नानाव्याख्यानप्रस्थानमूलानां सिद्धान्तभेदानां संग्रहणस्य इति कर्तव्यता उक्ता। अहं कथं करोमि? युक्त्या यत्र अपेक्षितं तत्र उपपादनं कुर्वन्नेव लिखामि अनतिविस्तरम् इत्युक्तं तृतीये श्लोके। अनेन एवं रूपेण अहं संग्रहं करोमि, अनतिविस्तरं लिखामि, युक्त्या यत्र अपेक्षितं तत्र उपपादनं कुर्वन्नेव लिखामि इत्यनेन भाष्यव्याख्यानप्रस्थानानां मूलभूतानां सिद्धान्तभेदानां संग्रहणे कर्तव्ये मम इति कर्तव्यता का इति आचार्येण बोधिता इति आचार्येण बोधितम्। एतावदुक्त्वा इमं विषयम् अत्रैव उपसंहरामि। अग्रे अग्रिमविषयाणां चर्चा भविता।